क्षेमङ्कराय सर्वेषां श्रीरङ्गेशाय मङ्गलमस्तु। श्रीस्तनकस्तूरी वासना वास्तुरसे श्रीहस्तिगिरिनाथाय देवराजाय मङ्गलं। कमलाकुचकस्तूरी कर्दमाङ्कितवक्षसे यादवाद्रिनिवासाय सम्पत्पुत्राय मङ्गलं। नीलाचलनिवासाय नित्याय परमात्मन सुभद्रा प्राणनाथाय जगन्नाथाय मङ्गलं। मङ्गलं कोसलेन्द्राय महनीय गुणाब्धये चक्रवर्तितनुजाय सार्वभौमाय मङ्गलं। मङ्गलाशासनपरैर्मदाचार्य सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलं। मङ्गलनीराजनं समर्पयामि, कर्पूरनीराजनं समर्पयामि, धूपदीपनैवेद्यं समर्पयामि। उल्लासपल्लवितपाल्तसप्तलोकी निर्वाहकोरक्तनेमकटाक्षलीलां श्रीरङ्गहर्म्यकरमङ्गलदीपरेखां श्रीरङ्गराजमहिषीं श्रियमाश्रयामः। सोच्छिष्टमालिका कन्दबन्धगन्धृचिष्णे विष्णुचित्ततनुजाय गोदायै नित्यमङ्गलं। भाष्यकाराय मङ्गलं, शटगोपाय मङ्गलं, शेषांशायास्तु मङ्गलं। मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलं। मङ्गलनीराजनं समर्पयामि, कर्पूरनीराजनं, धूपदीपनैवेद्यं सर्वं श्रीकृष्णार्पणम्।